नमः पापहारिणे नमः शशिदाय नमः आश्रित श्रीकराय नमः सौम्याय नमः ओम भक्तः वाञ्छितकाराय नमः ओम शान्ताय नमः कौवल्येश्वराय नमः सच्चिदानन्दविग्रहाय नमः ज्ञानिने नमः दयासुताय नमः गन्धाय नमः नागदीशाय नमः सिद्धिदायकाय नमः स्वल्पविलभयाय नमः अव्यक्तमूर्तये नमः आत्मकमूर्तये नमः इंद्रलोकये नमः तेजतमसाय नमः कौवल्यसुताय नमः मन्मथविग्रहाय नमः समस्त जगदाधाराय नमः हरिणे नमः वृषभवाहनाय नमः अग्रहिणे नमः ओम धीराय नमः कृष्णाय नमः विष्णुवे नमः रसक्रात्मके नमः श्री वरसिद्ध विनायक देवताभ्यो नमः अष्टोत्तरशतनाम सुवर्ण मंत्र पुष्पं समर्पयामि स्वामी ओम श्री स्वामी फुल वीडियो डाला दे गाता है फुल डाला అది ఫుల్ వీడియో అలా ఆపోజిట్ నువ్వు ఛానల్ నాకేమా నీపే ఓం మందో దేవస్యదేమహే దియోయోః ప్రచోదయా సత్యం వర్ధయే పరిసచ్యామి ఓం ప్రాణాయ స్వాహ వ్యానాయ స్వాహ సమానాయ స్వాహ బ్రహ్మణ్యే స్వాహ మధ్య మధ్య పురుషభ్యం అస్వ ప్రక్షయామి పాద ప్రక్షయామి శుద్ధ ఆచమనం సమర్పయామి విఘ్నేశ్వరాయ విద్మహే ఏకదంతాయ ధీమహి తన్నో విఘ్నేశ్వర ప్రచోదయాత్ ఇది కదలీపన నారికేల महानैवेद्यं समर्पयामि धूपमाग्रापयामि गन्धमेन प्रजाभूत मयि सम्भव गन्धं श्रीदासमेवले पद्ममालिनं द्वारवादोपमाग्रापयामि अनन्तरं मङ्गलं भगवान् विष्णुमङ्गलं मधुसूदनमङ्गलं पुंडरीकाक्ष मङ्गलं गरुडध्वज नीलासाय निवासाय नित्याय श्रीलक्ष्मीनाथाय जगन्नाथाय मङ्गलं कोसलेन्द्राय महादेवनाथे श्री वक्रतुण्ड महागणपति कर्पूर नीराजनं समर्पयामि ओम स्कंधाय नमः ओम गुहाय नमः ओम सुब्रह्मण्याय नमः ओम षण्मुखाय नमः ओम पालनेत्राय नमः ओम प्रभुवे नमः वेल मुर्गा वेल मुर्गा वेल मुर्गा स्कंदाग्रहाय नमः पालनेत्राय नमः प्रभुवे नमः पिंगलाय नमः कुंजिवासाय नमः मत्ताय नमः ब्रह्मन्ताय नमः वन्मन्ताय नमः सुरसेव्य सुचिताय नमः देवस्यानापन्ये नमः प्राज्ञाय नमः कृपनिधे नमः भक्तवत्सलाय नमः उमासुताय नमः सिद्धिधराय नमः कुमाराय नमः क्रौंचदारकाय नमः सिखवाहनाय नमः यशवाहने नमः यशनेत्राय नमः सिद्धिधराय नमः शिष्ण प्रपंचनाय नमः तारकासुर संहारिणे नमः रक्षबल विवर्धनाय नमः अहोतिये नमः पापदात्मकाय नमः जुम्भाय नमः प्रपंचाय नमः उन्मत्तवेशाय नमः अरामयाय नमः परमेष्टिने नमः परब्रह्मणे नमः प्रजापतये नमः ब्रह्मचारिणे नमः शक्तिगर्भाय नमः सिद्धिगर्भाय नमः विश्वयातसे नमः देशक्षमे पुष्पादिने शक्तिगर्भाय नमः निजसते नमः चरारग्निने नमः हरिवर्णाय नमः सिंहराय नमः वटवे नमः वटवेशुदे नमः पूष्णये नमः कवचाय नमः गुहाय नमः डंभाय नमः परमडंभाय नमः महाडंभाय नमः परमडंभाय नमः महाडंभाय नमः कुशवये नमः कारुणतीर्थदेहाय नमः कारुणातीत विग्रहाय नमः अनीश्वराय नमः अच्युताय नमः प्राणापाय वृद्ध्याय नमः वेदवेच्छाय नमः वेदगर्भाय नमः विराटत्वने नमः पुराणबुद्धवते नमः महासाम्यवते नमः गणवेशुदास्य नमः दोर्जकाय नमः रागनाशिनाय नमः अनंतमूर्ते नमः अनंताय नमः चिन्नीकृतनेत्राय नमः विजयहृदये नमः अक्षबलप्रधाय नमः वीरहृदये नमः रक्तक्षामाय नमः सुब्रह्मण्याय नमः गुहाय नमः तीर्थाय नमः ब्रह्मण्ये नमः ब्राह्मणप्रियाय नमः वंशवृद्धिकराय नमः ओम वल्ली देवसेना समेत सुब्रह्मण्य स्वामी देवताभ्यो नमः इति अष्टोत्तरशतनाम सुवर्ण मंत्र पुष्पं समर्पयामि ओम श्री स्वामी अस्त भगवान विश्वेश्वराय महादेवाय जगत्पताय त्रिभुवनांतकाय रुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वर सदाशिव महादेवाय नमः एके गुरु भिक्षा मंगला ओम भूर्भुवः स्वः तस्य विद्युद्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं वर्तेन